हरिः ओम इत्येतदक्षरमिदं सर्वं तस्योपव्याख्यानं भूतम भवद भविष्यदिति सर्वं ओंकार एव यच्चान्यत त्रिकालातीतं तदप्योंकार एव सर्वम एतद् ब्रह्मायमात्मा ब्रह्मस्वयमात्मा चतुष्पाद जागरितस्थानो बहिष्प्रज्ञः सप्तांग एकोनविंशति मुखः स्थूल भुग्वैश्वानरः प्रथमः पादः स्वप्नस्थानो अन्तः प्रज्ञः सप्तांग एकोनविंशति मुखः प्रविविक्त भुक्तैजसो द्वितीयः पादः यत्र सुप्तो न कश्चन कामं कामयते न कश्चन स्वप्नं पश्यति तत सुषुप्तम् सुषुप्तस्थान एकीभूतः प्रज्ञानघन एवानन्दमयो अय आनन्दभुक चेतोमुखः प्राज्ञः तृतीयः पादः एष सर्वेश्वरः एष सर्वज्ञः एषोऽन्तर्यामि एष योनिः सर्वस्य प्रभवाप्य यौ हि भूतानां नान्तः प्रज्ञं न बहिश प्रज्ञं न उभयतः प्रज्ञं न प्रज्ञानघनम् न प्रज्ञं न अप्रज्ञं अदृष्टं व्यवहार्यं ग्राह्यं लक्षणम् अचिन्त्यं व्यपदेश्यम् एकात्मप्रत्ययसारं प्रपञ्चोक्षमं शान्तं शिवं द्वैतं चतुर्थं मन्यन्ते स आत्मा स विज्ञेयः सोऽयमात्मा अध्यक्षरम् ओंकारो अधिमात्रं पादा मात्रा मात्राश्च पादा अकार उकारो मकार इति